तैघवे नमः बाहुभ्यां मुतये नमः जाते रुद्रशिवा ओम नमः शिवाय बोलते रहो। नमः शिवाय नमः शिवाय। संतमया गिरिसंतापिताकशीः जामि घुं गिरिसन्तहस्तिर्विवकसवे शिवाङ्गिरिततां कुरुमाहि गुंशीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षापदामसि यथानः सर्वमिदगदयक्ष्मगुं सुमना असता अद्यवोचदधिवका प्रथमोदैव्यो भिगः अहिंस सर्वाञ्जं भयं सर्वास जातु धान्यो धराचेः पराशुव असौ साम्रो अरुणौ तव बृहो सुमङ्गलः ये चैनगुं रुद्रा अभितोति सुश्रुताः सहसो वैखागुहेडहीमहे असौ जोगश्रपतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुतः अर्धः सदृशो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुखे अथो ये असुसुत्वानो हन्तेभ्यो करं नमः प्रमुञ्च धन्वान् समुभयोरात्म्योर्जम् जासते हस्तैकवः पराता भगवो वप विजयं धनुः कपर्णो विशल्यो बाणवान् उत अनेशं न्यसजायिकव आपुरुषनिखङ्गतिः जाते हि तिर्मीदुषमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमलक्ष्मय परिभुज परिते धन्वनो हि तिरस्मान् वृणक्तिश्रुतः तथो जैकुतिस्तवारेऽस्मन्निदेहितं वा अवतत धनुष्वगुं सहस्राक्षुषते कुधे निशीर्षशल्यानामुखा शिवो नः सुमना भव नमस्त आयुधायानातताय विष्णुव्यो भाभ्यां मुदते नमो बाहुभ्यां तव धन्वने मानो महन्तमुतमानो अर्भकं मानो क्षन्तमुतमानो चितं मानो वधेः पितरं मोतमातरं मानः प्रियास्तनुवो रुद्ररीरिख मानस्तोकेतनये मान आयुकिमानो गोकुमानो अश्वेखुरीरिकः मानो वीरां रुद्रभामिनो वधेरिह विक्मन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनाम्ने दिशांश पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्विञ्जराय तिखेमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लसाय व्याधिने नानां पतये नमो नमो भवस्सहेते जगतं पतये नमो नमो रुद्राय दत्तायिने क्षेत्राणां पतये नमो नमः सौताय हन्ते वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय दक्षाणां पतये नमो नमः उचैर्घोकाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सतनां पतये नमो नमः सहमानाय निव्याधिने अव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय सेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणे गुदिमते तस्कराणां पतये नमो नमः श्रितायभ्यो जिघ्रागुंशद्भ्यो मृषतां पतये नमो नमो श्रीमद्भ्यो नक्तं चरद्भ्यो विग्रन्थानां पतये नमः नमो स्नेहिणे गिरिचराय कुलञ्चानां पतये नमो नमः कुमद्भ्यो धनवाय वशवो नमो नमः आतनवानेभ्यः प्रतिदधाने वशवो नमो नमः आयच्छद्भ्यो सद्वशवो नमो नमो विसृजद्भ्यो विद्युद्वशवो नमो नमः स्वपद्भ्यो जाग्रद्वशवो नमो नमः शयानेभ्य आसीने वशवो नमो नमः तिषदो धावद्वशवो नमो नमः सभाभ्यः सभापति वशवो नमो नमो श्वेभ्यो स्वपति वशवो नमो नमः आव्यादिनेभ्यो विविध्यन्ते वशवो नमो नमो गणाभिसृंहते वशवो नमो नमो गणेभ्यो गणपति वशवो नमो नमो व्रातेभ्यो व्रातपति वशवो नमो नमो गृत्सेभ्यो गृत्सपति वशवो नमो नमो विरूपेभ्यो विश्वरूपे वशवो नमो नमः सेनाभ्यः सेनानि वशवो नमो नमो रथिभ्यो अरथे वशवो नमो नमः शत्रुभ्यः संग्रहीतृ वशवो नमो नमो महद्भ्यो अर्वके वशवो नमः नमः चवोरथकारे वशवो नमो नमः कुलालेभ्यः कर्मारे वशवो नमो नमो निघादेभ्यः पुञ्जिष्टे वशवो नमो नमः स्वनिभो मृगये वशवो नमो नमः स्वभ्यः स्वपति वशवो नमो नमो भवाय च रुद्राय च नमः शरवाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपटिने च वितकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशजाय च शिपिविष्टाय च नमो मेरुषमाय च घुमते च नमो रश्वाय च वामनाय च नमो बृहते च वरकीयसे च नमो वृद्धाय च स्वृद्धे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च वश्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठ्याय च कनिष्ठ्याय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पकलभाय च नमो जघन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च अवसान्याय च नमो वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आशुकेणाय च सुरथाय च नमः शूराय च अवभेदिने च नमो विल्मिने च कवचने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमिसाय च नमो निखङ्गिणे च गुदिमते च नमस्तीक्ष्णे खवे च आयुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुताय च पथ्याय च नमः काट्याय च नीप्याय च नमः
कुल्याय च सरस्याय च नमो नादेयाय च वैशन्त्याय च नमः कूप्याय च वट्याय च नमो भिद्र्याय च तप्याय च नमो मेघ्याय च विदित्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रीवधाय च दूरीवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः सप्याय च भेन्याय च नमः शिखर्याय च प्रभाजाय च नमः केगुंशिलाय च शरणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपत्याय च नमः व्रज्याय च गोष्ठ्याय च नमः स्वल्प्याय च गेह्याय च नमः हृदयाय च निवेष्ट्याय च नमः काट्याय च कपरिष्ठाय च नमः शोक्याय च हरित्याय च नमः पागुंशव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः उर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमो उद्गुर्माणाय च घनते च नमः आखिदते च प्रखिदते च नमो इकुकिद्भ्यो धनुष्कृतवचवो नमो नमो वह किलिकेभ्यो देवानागुहृदयेभ्यो नमो विष्णुवत्केभ्यो नमो विक्षणकेभ्यो नमः आनिहतेभ्यः द्रापे दशस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनामाभेमारुङ्मोचनः किञ्चन मम दयिमा रुद्राय तवशे कपदिने शयधीराय प्रभरामहे मतेः यथा समस्वदिक्पदे चतुष्पदे विश्वं पुष्पङ्ग्रामे यस्मिन् नातुरं जाते रुद्रशिवातनुः शिवा विश्वाः भेखजे शिवारुतस भेखजे तयानो मृडजीवशे परिणोरुदसहेते वृणक्तु परित्वखसदुर्मतिरघायोः अवस्थिरामघवसन्मुखमीढवस्तोकायतनयाय मृडमे दुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिम्बस्वान् आचर पिनाकं विवृदागहि विकृतविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो नमस्मन्निव पन्तुताः सहस्राणि सहस्रशो भावोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि च रुद्र अधिभूम्याम् तेखागुं सहस्रयोजनेव धनवानि तन्मसि अस्मिन् महत्यण्डवेन्तरिक्षे भव अधीतेखागुं सहस्रयोजनेव धनवानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रापशिताः तेखागुं सहस्रयोजनेव धनवानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वादः क्षमाचराः तेखागुं सहस्रयोजनेव धनवानि तन्मसि जे वृषे वसत्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रयोजनेव धनवानि तन्मसि जे भूतानामधिपतयो विशिखाचः कपलिनः तेखागुं सहस्रयोजनेव धनवानि तन्मसि जे पथां पथिरक्षय अहिलवृतः आयुजितः तेखागुं सहस्रयोजनेव धनवानि तन्मसि जे तीर्थानि प्रचरन्ति शिरकाहस्तानि खङ्गिणः तेखागुं सहस्रयोजनेव धनवानि तन्मसि जन्ये कोऽपि विदहन्ति पात्रे कुपिवतो जनान् तेखागुं सहस्रयोजनेव धनवानि तन्मसि ज एतावन्तस्य भूयागुं सचदिशो रुद्राभितिष्ठिरे तेखागुं सहस्रयोजनेव धनवानि तन्मसि नमो रुद्रेभ्यो जे दिविजय कामरिकमिकवः तेभ्यो दश प्राचीर्दश दक्षिणादशपते चीर्दशो धीचीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते न मृडयन्तु ते जन्तिखोचनो देशितमेघाञ्जं भेदद्मः नमोस्तुत्रेभ्यो जेन्तरिक्षे जे खाम्बातैखवः तेभ्यो दश प्राचीर्दश दक्षिणा दशपते चीर्दशो धीचीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते न मृडयन्तु ते जन्तिखोचनो देशितमेघाञ्जं भेदद्मः नमोस्तुत्रेभ्यो जे पृथिव्यां जे खामन्दमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दशपते चीर्दशो धीचीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते न मृडयन्तु ते जन्तिखोचनो देशितमेघाञ्जं भेदद्मः ॐ स्व ॐ भ ॐ भू ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ नमो भगवते रुद्राय साम्ब सदाशिवाय मृत्युञ्जयाय नमः जलाभिषेकं समर्पयामि शरणं